पासात्वयाव्यो निकृतं विमानन्तार्क्ष्यः कुमारस्त्वमरिष्टनेमिः त्वं वज्रभृद्भूतपतिस्त्वमेव कामः प्रजानान् निहितासु सोमे स्वाहा स्वदायच्च वषट्करोति रुद्रः पशूनां गुहया निमग्नः कुमारस्त्वमरिष्टनेमिः त्वं विक्रयश्च कालक्रमस्त्वं परमाक्षरं च अर्तो यजोगं क्षप्रसवन्ति वक्त्राट् सामानि सम्राट् वसुर्गं विरजस्कबाहुगुं हिरण्मयं वेदविदातानि तत्र सुतेत्यस्त्वया व्रतं जगदुल् विशिष्ट्वा सर्वा भवनस्य नादः अजस्त्वमग्रे वैरण्यरेता यज्ञस्त्वमेवैकविभुः पुराणः ज्ञाप्तं त्वया निहितासु सोमे स्वाहा रवं पुराणकं सर्वभूतकं हिरण्यम्